हरि ओम। सर्वेभ्यो नमः। प्रश्नोत्तरविधिना लघुसिद्धान्तकौमुद्याः अध्ययनं कुर्मः। सन्धिः कुत्र नित्यः न भवति। एकपदे धातूपसर्गयोः समासे वाक्ये संहितैकपदे नित्या धातूपसर्गयोः नित्या समासे वाक्ये तु सा विवक्षामपेक्षते। इको यणचि इति सूत्रे कति पदानि? त्रीणि, द्वे, एकं, चत्वारि। त्रीणि पदानि सन्ति। इकः षष्ठ्यन्तं पदं, यण प्रथमान्तं पदं, अचि सप्तम्यन्तं पदम्। इको यणचि इति सूत्रस्य उदाहरणं नास्ति। उपेन्द्रः, शुद्ध्युपास्यः, लाकृतिः, धात्रंशः। उदाहरणं नास्ति। उपेन्द्रः इति आद्गुणः इत्यस्य उदाहरणं वर्तते। इको यणचि इत्यत्र इक् प्रत्याहारस्थ इवर्णः कीदृशः? विधीयमानः, अविधीयमानः, आगमः, प्रत्ययः। इको यणचि इत्यत्र इक् प्रत्याहारस्थ इवर्णः कीदृशः? अविधीयमानः। यतोहि इको यणचि इत्यनेन यणः विधानं क्रियते, अतः य, व, र, ल एते वर्णाः विधीयमानाः सन्ति। इको यणचि इति कीदृशं सूत्रम्? संज्ञासूत्रम्, परिभाषासूत्रम्, अतिदेशसूत्रम्, विधिसूत्रम्। विधिसूत्रम् यतोहि आदेशः क्रियते अनेन सूत्रेण, विधानं क्रियते। शुद्ध्युपास्यः इत्यत्र कः सन्धिः? यणसन्धिः, गुणसन्धिः, अयादिसन्धिः, वृद्धिसन्धिः। यणसन्धिः सुधी उपास्यः इकारस्य स्थाने यकारः। शुद्ध्युपास्यः इत्यत्र कः समासः? कर्मधारयः, बहुव्रीहिः, तृतीया तत्पुरुषः, द्वितीया तत्पुरुषः। तृतीया तत्पुरुषः। लौकिकविग्रहः वर्तते सुधीभिः उपास्यः। अर्थः अस्ति विष्णुः अथवा रामः। अनियमे नियमकारिणी रिक्तस्थानं पूरयत। अनियमे नियमकारिणी विधिः, अनियमे नियमकारिणी परिभाषा, अनियमे नियमकारिणी वृद्धिः, अनियमे नियमकारिणी बुद्धिः। अनियमे नियमकारिणी परिभाषा। तस्मिन् नीतिनिर्दिष्टे पूर्वस्य इत्यत्र कति पदानि?
एकं द्वे त्रीणि चत्वारि चत्वारि पदानि तस्मिन् इति सप्तम्यन्तं पदम् इति अव्ययपदं निर्दिष्टे सप्तम्यन्तं पदं पूर्वस्य षष्ठ्यन्तं पदम् चतुष्पदमिदं सूत्रम् अथवा अनेकपदमिदं सूत्रम् तस्मिन् इति निर्दिष्टे पूर्वस्य इत्यत्र निर्दिष्टग्रहणं किमर्थम् आनन्तर्यार्थम् उच्चारणार्थं पादपूर्त्यर्थं तुलनार्थम् आनन्तर्यार्थम् अव्यवहितत्वार्थम् स्थानेन्तरतमः इत्यत्र कति पदानि एकं द्वे त्रीणि चत्वारि द्वे पदे स्तः स्थाने सप्तम्यन्तं पदम् अन्तरतमः प्रथमान्तं पदम् द्विपदमिदं सूत्रम् स्थानेन्तरतमः इति कीदृशं सूत्रम् परिभाषासूत्रम् संज्ञासूत्रम् विधिसूत्रम् अधिकारसूत्रम् परिभाषासूत्रम् स्थानेन्तरतमः इत्यत्र स्थानपदस्य कः अर्थः आकाशः दिशा सूत्रं प्रसंगः प्रसंगः स्थानेन्तरतमः इत्यत्र अंतरपदस्य कः अर्थः अंतरालः भेदः सदृशः अन्तिमः सदृशः अंतरतमः इत्यत्र कः प्रत्ययः तमः तरप तमप अह तमप प्रत्ययः अतिशायने तमभिष्ठनौ इति सूत्रेण आन्तर्यम् अथवा सादृश्यं कतिविधम् एकविधं द्विविधं त्रिविधं चतुर्विधं सादृश्यं कतिविधम् आन्तर्यं कतिविधं चतुर्विधं स्थानकृतम् अर्थकृतं गुणकृतं प्रमाणकृतं स्थानार्थगुणप्रमाणकृतानि सादृश्यानि भवन्ति सुधय उपास्यः इति स्थितौ धकारस्य द्वित्वविधायकं सूत्रं किम् अनचि च अनुदात्तङ्गित आत्मनेपदम् अचोरहाभ्यां द्वे यणः प्रतिषेधो वाच्यः अनचि च अचः परस्य यरो द्वे वास्तो न त्वचि इति सूत्रवृत्तिः अनचि च इति सूत्रे कति पदानि सन्ति एकं द्वे त्रीणि चत्वारि द्वे पदे स्तः अनचि इति सप्तम्यन्तं पदं च इति अव्ययपदं द्विपदमिदं सूत्रम् अनचि अत्र कः समासः द्वन्द्वः नञ् तत्पुरुषः अव्ययीभावः
द्वन्द्वगर्भित तत्पुरुषः। नय तत्पुरुषः। अनचि इत्यत्र नयः कोऽर्थः? पर्युदासः, विरोधः, प्राशस्त्यं, प्रसज्य प्रतिषेधः। प्रसज्य प्रतिषेधः। द्वौ नयौ तु समाख्यातौ पर्युदास प्रसज्यकौ। पर्युदासः सदृग्राही, प्रसज्यस्तु निषेधकृत्। प्राधान्यं हि विधेर्यत्र प्रतिषेधे प्रधानता। पर्युदासः सविज्ञेयो यत्रोत्तरपदेन नय। अप्राधान्यं विधेर्यत्र प्रतिषेधे प्रधानता। प्रसज्यस्तु सविज्ञेयः क्रियया सह यत्र नय। अनचि च इति कीदृशः विधिः? विकल्पविधिः, नित्यविधिः, प्रविधिः, उत्तरविधिः। विकल्पविधिः यतो हि एतेन सूत्रेण विकल्पेन द्वित्वकार्यं विधीयते। झलां झषि इति सूत्रेण कति पदानि इति सूत्रे कति पदानि सन्ति? 1 2 3 4। त्रीणि पदानि। झलां षष्ठ्यन्तं, झष् प्रथमान्तं, झषि सप्तम्यन्तं पदम्। त्रिपदमिदं सूत्रम्। संयोगान्तस्य लोपः इति सूत्रे कति पदानि सन्ति? 1 2 3 4। द्वे पदे स्तः। संयोगान्तस्य षष्ठ्यन्तं लोपः प्रथमान्तं द्विपदमिदं सूत्रम्। संयोगान्तस्य लोपः इति कीदृशं सूत्रम्? विधिसूत्रं, परिभाषासूत्रं, नियमसूत्रं, संज्ञासूत्रम्। विधिसूत्रम्। संयोगान्तस्य लोपः इत्यत्र कस्य सूत्रस्य अधिकारः आगच्छति? अलोन्त्यस्य, धातोः, समर्थः पदविधिः, पदस्य। अतएव अस्य सूत्रस्य अर्थः भवति संयोगान्तं यत् पदं तस्य लोपः स्यात्। अलोन्त्यस्य इति सूत्रे कति पदानि सन्ति? 1 2 3 4। द्वे पदे स्तः। अलः इति षष्ठ्यन्तम्, अन्त्यस्य प्रथमान्तम्। अलोन्त्यस्य इति कीदृशं सूत्रम्? विधिसूत्रं, परिभाषासूत्रं, नियमसूत्रं, संज्ञासूत्रम्। अलोन्त्यस्य इति कीदृशं सूत्रम्? परिभाषासूत्रम्। सुदधय उपास्यः इत्यत्र धकारोत्तरवर्तिनः यकारस्य लोपनिषेधः केन? यणप्रतिषेधो वाच्यः इत्यनेन, अनचि च इत्यनेन, एचोयवायावः इत्यनेन, पूर्वत्रा सिद्धम् इत्यनेन। यकारस्य लोपनिषेधः यणप्रतिषेधो वाच्यः इति वार्तिकेन। अशुद्धः विच्छेदः कः? धाता अंशः, मधु अरिः, लृ आकृतिः, सुधी उपास्यः। धाता अंशः इति अशुद्धः विच्छेदः अस्ति। धात्री अंशः इति भवितव्यः आसीत्।
कस्मिन् प्रयोगे अनचि च इति सूत्रेण द्वित्वं न क्रियते। शुद्ध्युपास्यः मध्वरिः धातृंशः लाकृतिः अनचि च इति सूत्रेण द्वित्वविधानं कुत्र न क्रियते। लाकृतिः इत्यत्र द्वित्वविधानावकाशः नास्ति। धन्यवादः। नमो नमः। जयतु संस्कृतं, जयतु भारतम्।